मारुतं वृक्षगीशसे तुन्वादैररुणैर्यादिशङ्गयस्तं पोषापि ददत्वासिनुत्मना आभो राजानवद्वरस्य रुद्रगं होदारगं सद्गीरगं रोदस्योः अग्निं पुरातनयित्वारसित्तादिरण्यरोपमसे गृणध्वं न कर्मणा न प्रतिघातनेन त्यागेनैके अमृतत्वमानसुः परेण नागन्निहितं गुहायां विप्रायते तद्यतयो विसन्ति वेदान्तविज्ञानसुनस्थिराता सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परिमुच्यन्ति सर्वे चक्रं विभावं परमेश्वबोधं यत्पुण्डरीकं पुरमस्य सद्गस्तं तत्रापि दग्धं गगनं विशोकतस्मिन्निगरन्दस्तदुभासितम् योगीदादोस्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रहरेणस्य यद्वरस्य महेश्वरः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै निगता प्रणदास्पदा महाभट्टारिकायै महाभद्रकाल्यै नमः वेदोक्त मंत्रपुष्पार्चनं समर्पयामि।